नमो नमः। सर्वेषां स्वागतं। मङ्गलेन आरम्भः। ॐ ब्रह्मा रुद्रकुमारः हरिवर्णयमाः वह्निरिन्द्रकुबेरः चन्द्रादित्यो सरस्वती युगनगाः वायुर्विभुजङ्गाः सिद्धानद्योषिणो श्रीः दितिरदितिसुताः मातर मातरश्चण्डिकाद्याः वेदास्तीर्थानि यज्ञाः गणवसुमुनयः पान्तु नित्यं ग्रहाश्च मनवे वाचस्पतये शुक्राय पराशराय ससुताय चाणक्याय च विदुषे नमोऽस्तु नयशास्त्रकर्तृभ्यः सकलार्थशास्त्रसारं जगति समालोक्य विष्णुशर्मेदं तन्त्रै पञ्चभिरेतत् चकार सुमनोहरं शास्त्रम्। सुप्रभातं। दृश्यते वा अत्र पुस्तकम्? आं महोदय। अस्तु अस्तु, धन्यवादः। यथा भवन्तः जानन्ति, पूर्वं तत्र मन्तरकः हिरण्यकं वदति स्म। पूर्वम् एतस्मात् कथनात् पूर्वं, सोमिलकस्य कथा कथनात् पूर्वं कुत्र वदति चेत् तत् चिन्ता मास्तु, अत्रैव निवसतु, गृहं नगरं त्यक्त्वा धनमपि गतम्, इदानीं चिन्ता मास्तु इति यदा कूर्म वदति, मन्तरकः कूर्म वदति हिरण्यकं, तत्र भवन्तः स्मरेयुः, उत्साहसम्पन्नम् अदीर्घसूत्रं क्रियाविधिज्ञं व्यसनेषु असक्तं शूरं कृतज्ञं दृढसौहृदं च लक्ष्मीः स्वयं मार्गति वासहेतोः इति उक्तम्। अपरं प्राप्तः अपि अर्थः, धनं प्राप्तमपि कर्मप्राप्त्या नश्यति इति वदति पूर्वम्। तदेतावन्ति दिनानि, क्षम्यतां, तदेतावन्ति दिनानि त्वदीयम् आसीत्, मुहूर्तमपि अनात्मीयं भोक्तुं न लभ्यते इति उक्त्वा स्वयम् आगतमपि विधिना अपह्रियते इत्यपि वदति। अत्र मुख्यम् एतत् श्लोकमस्ति। अर्थस्य उपार्जनं कृत्वा नैव भोगं समश्नुते, कथं चेत् अरण्यं महदासाद्य मूढः सोमिलकः यथा इति वदति मन्तरकः। तदानीं हिरण्यकः वदति, कथमेतत्, कथां विस्तारेण वदतु इति वदति। तदा कथा आरभ्यते, सोमिलकः कथा। तद् अहं स्मारयामि, भवन्तः स्मरन्ति एव, परन्तु पुनः स्मरणम् उचितमिति मन्ये। अतः अग्रे गच्छामि। इदानीं कथा अन्ते किं भवति, तत्र अन्ते किं भवति, सोमिलकः वदति, पुरुषं वदति। तत् पुरुषं यदा वृक्षे रज्ज्वा स्वग्रीवां बद्ध्वा स्वप्राणान् त्यजामि इति यदा चिन्तयति, तदा पुरुषः वदति। तदानीं किं वदति एषः सोमिलकः, शिथिलौ च सुबद्धौ च पततः पत्तो न वा निरीक्षितो मया भद्रे दशवर्षाणि पञ्च च तयोस्तत् पश्चादपि पतो न भविष्यति तदेव स्वस्थानं गच्छावः अतोऽहं ब्रवीमि शिथिलौ च सुबद्धौ च पततः पततो न वा निरीक्षितो मया भद्रे दशवर्षाणि पञ्च च इति वदति। तदानीं पुरुषः वदति, यदि एवं तद् गच्छ, तर्हि गच्छ भूयोऽपि वर्धमानपुरम् इति वदति। तत्र वर्धमानपुरे कौ वसतः, तत्र द्वौ वणिक्पुत्रौ वसतः, एकः गुप्तधनः, द्वितीयः उपभुक्तधनः इति वयं श्रुतवन्तः गतवर्गे। ततः तयोः स्वरूपं बुद्ध्वा, तयोः गुणान् स्वरूपम् इत्यादि सम्यक् बुद्ध्वा एकस्य वरः प्रार्थनीयः। उपभुक्तधन सदृशं जीवनम् अग्रे वा, गुप्तधन सदृशं जीवनम् अग्रे वा, धनस्य विषये यदि ते धनेन प्रयोजनम् अभक्षितेन, इत्युक्ते धनं भवति परन्तु
तस्य अनुभवं न करोमि, तस्य अभक्षितेन धनं तत्र भवति इति तदेव आवश्यकम् इति वदति एषः। यतोहि आदरणगौरवं भवति लोके इति वदति किल। ततः त्वमपि गुप्तधनं करोमि, यदि अभक्षितेन प्रयोजनं तर्हि गुप्तधनं करोमि। केवलं तत्र धनं भवति, परन्तु कदापि अभक्षितं भवति, व्ययं न भवति, धनं तत्र भवति। अथवा दत्तभोग्येन धनेन ते प्रयोजनम् इत्युक्ते एतस्य धनं भवति, परन्तु सर्वदा ददाति एव। एवम् उभयत्रापि न्यूनमेव भवति धनं हस्ते, अथवा दत्तभोग्येन धनेन ते प्रयोजनं तदुपभुक्तधनं करोमि इति पुरुषः वदति। तदा एवमुक्त्वा अदर्शनं गतः पुरुषः। सौमिलकः अपि विस्मितमनाः आश्चर्यं प्राप्य भूयोऽपि वर्धमानपुरं गतः। अथ सन्ध्यासमये श्रान्तः कथमपि तत् पुरं प्राप्तः। यद्यपि श्रान्तः तथापि तत् पुरं कथञ्चित् प्राप्तः। पुनः गुप्तधनगृहमपि पृच्छन् पृच्छन् अतिकष्टेन, कृच्छ्रात् अतिकष्टेन लब्ध्वा इत्युक्ते तत् गृहं, गुप्तधनगृहं लब्ध्वा कदा अस्तमितसूर्ये, यदा सूर्यः अस्तमितः भवति तस्मिन् समये, अस्तमिते सूर्ये, तदानीं गुप्तधनं गृहं प्रविष्टः एषः सौमिलकः इति कथा। वयं पठितवन्तः एतत् पुनस्मरणार्थं पुनः अत्र पश्यामः। अथ एषः गुप्तधनः असौ भार्यापुत्रसमेतेन, क्षम्यताम्, एषः सौमिलकः गुप्तधनेन निर्भत्स्यमानः इत्युक्ते तत्र क्रोधभावेन आदरणं न भवति, अनादरणं भवति, आदरणं न भवति इति अर्थः अस्ति। गुप्तधनेन निर्भत्स्यमानः एषः सौमिलकः कैः सह तिष्ठति गुप्तधनः इत्युक्ते भार्यापुत्रसमेतः गुप्तधनः। तेन भार्यापुत्रसमेतः गुप्तधनः तेन निर्भत्स्यमानः सौमिलकः हठात् गृहं प्रविश्य उपविष्टः इति। तत् गृहं प्रविश्य उपविष्टः। ततश्च किञ्चित् कालानन्तरं भोजनवेलायां तस्यापि भक्तिवर्जितं किञ्चित् अशनं दत्तं। भारते अतिथि आगच्छति चेत् सत्कारं भवति, किञ्चित् भोजनं भवति। प्रयाणे ते गच्छन्ति, तस्मिन् काले तथा आसीत्, परस्पर सहायम् आसीत् तस्मिन् काले। तस्यापि भक्तिवर्जितं किञ्चित् भोजनं दत्तम्। अशनम् इत्युक्ते भोजनं, किञ्चित् भोक्तुं किञ्चित् अशनं दत्तं। ततश्च तत् किञ्चिदपि तत् भुक्त्वा तत्रैव यावत् सुप्तः इत्युक्ते शयनसमये, निशीथे नाम रात्रौ, निशीथे रात्रिसमये किं पश्यति निशीथे पश्यति तावत् तौ अपि द्वौ पुरुषौ, तौ इदानीं भवन्तः अपि वदन्तु, तयोः द्वयोः पुरुषयोः केन चिन्तनेन, केन धर्मेण कार्याणि ते कुर्वन्ति इति अग्रे वदन्तु भवन्तः अपि। द्वौ पुरुषौ परस्परं वदतु। अत्र किमर्थं भक्तिवर्जितम् इति उक्तमस्ति? भक्तिः कुतः वर्जितः जातः अस्मिन् भोजने इति? किमर्थं चेत् सः गुप्तधनः खलु, इष्टं नास्ति दातुम्। अस्तु अतः सम्यक् उक्तं। तदेव उत्तरम्, उत्तमप्रश्नः, उत्तमम् उत्तरम्।
एवं इत्युक्ते पुनः यथा अनद् महोदय उक्तवान् तत्र आदरण न भवति इत्येव सारांशः। यदा अतिथिः आगच्छति तदा दातुं न इच्छति इत्यपि सत्यं। तर्हि भवन्तः अग्रे अपि वदन्तु एषः कर्तृपुरुषः कर्मपुरुषः त्वयोः किं तत् कार्यं तयोः किं कर्तव्यं ताभ्याम् इति भवन्तः अग्रे वदन्तु। इदानीं तत्र एकः वदति नाम कर्मपुरुषः वदति कर्माधिष्ठानपुरुषः वदति नाम अत्र पुरुषः दैवम् इत्युक्ते entities in the universe. All the actions performed, performers will perform actions, no? There has to be certain consequences. So that consequences, this guy is responsible, Karta Purushaha. Then on the flip side, all the actions are taking place in the universe, regardless of who is doing. But the consequences of the actions are also happening. So there are two things happening in the universe. So that is what the author is driving us to think. Oh, but then when the doer does the things, he does not have control on the results. But then the actions are done, all actions are also not productive. So that is what is confusing to all of us. So that insight, how these two conversation insight is what the author is driving us. We're pretty deep actually, we think. That's why I want you to have your input as well. अस्तु अग्रे गच्छामः। तत्र एकः पुरुषः वदति भोः कर्तः किं त्वया अस्य गुप्तधनस्य अन्यः अधिकः व्ययः निर्मितः यत् सोमिलकस्य अनेन भोजनं दत्तम्। इदानीं तस्य अधिकं धनं नास्ति, किमर्थं किञ्चित् अधिकं धनस्य व्ययम् अभवत्, इदानीं व्ययः निर्मितः, कथम् एतत् न कर्तव्यः किल इति वदति। तदयुक्तं त्वया कृतम्, एतत् सम्यक् न कृतं त्वया। पुनः तौ कोलाहलं कुरुतः। इदानीं सः आह, इदानीं कर्तृपुरुषः आह, भो कर्मन् न मम अत्र दोषः, मया पुरुषस्य लाभप्राप्तिः दातव्या। तत् परिणतिः, परिणामः तदनन्तरं पुनः त्वत् आयत्ता। Then it is your responsibility to adjust the accounting up and down. तत् परिणतिः पुनः त्वदायत्ता इति। अथ एषः यावदुत्तिष्ठति, सुमिलकः निद्रायाः यावदुत्तिष्ठति तावत् गुप्तधनः विसूचिकया, इत्युक्ते रोगः, रोगेण, सम् कलरा सम् फीवर् तादृशं रोगेण खिद्यमानः, इत्युक्ते दुःखितः भवति, खिद्यमानः, रुजाभिभूतः, रुज् धातु रोगः इति अस्ति, तत् अहं दर्शयामि अत्र। अत्र रुज्, रुज् धातु रोगः इति, अत्र रुजु भंगे इति, दुख या रोग से पीड़ित होना, टेढ़ा है ना, तत्र रुजति, रुजतः, रुजन्ति, रुजामि, एतत् रोगं यः अनुभवति रुजति इत्यपि अर्थः अस्ति। अस्तु, एवं रुज अभिभूतः, रोगेण अभिभूतः इत्युक्ते रोगेण सन्तप्तः, अभिभूतः, रोगः एव इदानीं कंट्रोल करोति इति, अभिभूतः क्षणं तिष्ठति। ततः द्वितीये दिने, अन्ये नाम दिने, तत् दोषेण, इत्युक्ते तत् रोगेण, तत् दोषेण किं भवति, तस्य गुप्तधनस्य कृत उपवासः भवति, खादितुं न शक्नोति, माइनस् भवति, एकम् आहारं यत् भोजनं दत्तं तत् व्ययं, that expenses will be subtracted because of the next. That's what Karma Purusha will do.
So the accounting, ततो द्वितीयानि तद्दोषेण कृतोपवासः सञ्जातः सोमिलकः अपि प्रभाते तत् इदानीम् एतावत् अभवत् एतत् कर्मपुरुषः तत् एवं करोति सोमिलकोऽपि प्रभाते तत् गृहात् इत्युक्ते गुप्तधनगृहात् निष्क्रम्य उपभुक्तधनं गृहं गतः ततः निष्क्रम्य उपभुक्तधनगृहं गतः प्रभाते अस्तमिते सूर्ये तत्र गच्छति प्रभाते उपभुक्तधनगृहं गतः तेनापि च अभ्युत्थानादिना सत्कृतः यदा अतिथिः गृहम् आगच्छति झटिति उत्तिष्ठति अभ्युत्तिष्ठति अभ्युत्थानादिना सत्कृतः सत्कारं करोति ते स्वागतं स्वागतम् इति सर्वं कुशलं वा सर्वं भवति किल जलम् इत्यादि भवति किल सत्कृत विहित भोजनाच्छादन सम्मानः तस्य एव गृहे भव्य शय्याम् आरुह्य सुष्वाप इति अस्ति विहित भोजन आच्छादन सम्मानः इत्युक्ते किं किं विदधाति एषः उपभुक्तधनः किं किं विदधाति विहितम् इत्युक्ते विदधाति किं विधानं करोति भोजनम् आच्छादनं सम्मानम् इत्यादि सर्वं करोति एवं सत्करोति इति अर्थः कथं सत्करोति इत्युक्ते सत्कृतः कथम् इत्युक्ते एवं तस्यैव गृहे इत्युक्ते उपभुक्तधनस्य गृहे एव भव्यशय्याम् इत्युक्ते सुन्दरं शय्यम् अति मनोहरम् इत्येव भव्यम् इति अर्थः शय्याम् आरुह्य तत्र आरुह्य सुष्वाप इत्युक्ते शयनम् इत्युक्ते अतीव विश्रामम् इति एवं सत्कृतः विश्रामं करोति ततश्च इदानीं यदा अनन्तमहोदय उक्तवान् अत्र भेदः अस्ति भव्य महोदय भवती उक्तवती तत्र भेदः अस्ति इदानीं तत्र गत्वा किम् अनुभवति अत्र आगत्य अपि किम् अनुभवति एषः सोमिलकः इति भेदः अस्ति ततश्च निशीथे इत्युक्ते रात्रौ यावत् पश्यति तावत् तौ एव द्वौ पुरुषौ मितः इत्युक्ते परस्परं मितः मन्त्रयतः नाम वार्तालापं कुरुतः मितः पुनः कोलाहलमेव अथ तयोः एकः आह भोः कर्तः अनेन सोमिलकस्य उपकारं कुर्वता प्रभूतः व्ययः कृतः कथम् एक्स्ट्रा कथम् इति वदति पूर्वं मैनस् कथम् इति पूर्वं कोलाहलः यत्र गुप्तधनस्य गृहे तत्र कोलाहलः वै मैनस् हियर् वै एडिशन् इति कोलाहलं करोति अनेन सोमिलकस्य उपकारं कुर्वता प्रभूतः व्ययः कृतः तत् कथय कथम् अस्य उद्धारकविधिः इदानीं this expense has occurred here like how do we fill this up is what he says now there how do you subtract that is what he says there here it is like how do I fill this money is what he says uddharaka vidhi bhavishyati katam iti vadati katam asya uddharaka vidhi bhavishyati iti anena sarvametat व्यवहारक गृहात् समानीतम् सः भो कर्मन् अनेन सर्वमेतत् व्यवहारकगृहात् इत्युक्ते तत्र भवन्ति किल किं वदामि तत् एवं भवति अत्र एकं गृहं भवति पार्श्वे यत्र न you have to fill it again. It's like you borrow something from there, like that type of thing. Vyavahara gruha. We have to vyavahara gruhe kim bhavati punah tatra datavyam bhavati. Sarvam etat vyavahara gruhat samanitam asti dhanam
सः आह इदानीम् एषः वदति कर्तृ अधिष्ठानदेवता वदति भो कर्मन् मम कृत्यमेतत् कृत्यमेतत् I got to do this मम कर्तव्यमेतत् I need to do this I got to do this do whatever you want is this parinatihi twadayata means the what you need to up and down the accounting that consequence parinati is consequence tat twadayata iti vadati itukte त्वत् your responsibility एवं ते तथैव ते सम्भाषणं कुर्वन्ति इति अथ प्रभातसमये राजपुरुषः राजप्रसादजं धनम् इत्युक्ते राजप्रसादजं तत् अनुग्रहेण राजपुरुषः प्रभातसमये धनम् आदाय समायातः उपभुक्तधनाय समर्पयति. So somehow the moment the karman listens to karta that I'm not going to do anything, then karma purusha will take the responsibility and he did his magic. And then prabhate kim bhavati prabhata samaye rajapurushaha agacchati upabhukta dhana gruham agacchati upabhukta dhanaya dhanam yat raja anugrahena praptam raja prasadajam dhanam tat agatya samayataha rajapurushaha samarpayati upabhuktana. Now with this, that addition took place. He will feel that wherever he took the money and spent, that money he gets back. So that accounting is, here the accounting is completed. There the accounting was that minus of the bhojanam, that expense bhojanam, that has to be filled there. So thus Karma Purusha does this here and Kartru Purusha does that there. तदृष्ट्वा सोमिलकः चिन्तयति सञ्चयरहितोऽपि वरम् एषः उपभुक्तधनः न एषः कदर्यः गुप्तधनः असौ कदर्यः गुप्तधनः उक्तं च तर्हि इदानीम् उपभुक्तधनः एव वरम् एषः उपभुक्तधनः इति वदति उपभुक्तधनः सञ्चयरहितः अपि because he is सञ्चयरहितः अपि एषः एव. So he compares the two and he determines that he is better before he takes her. इदानीम् अग्रे गच्छामः वा एतत् चर्चां कुर्मः वा इति मम प्रश्नः अस्ति. किञ्चित् अग्रे गत्वा चर्चां कुर्मः. इदानीं कदर्यः गुप्तधनः इत्युक्ते किं? कदर्यः गुप्तधनः इत्युक्ते किं? यथा किं तत् पदं धनं यस्य भवति किञ्चिदपि अन्येषां न ददाति तस्य नाम किम्? स्मरन्ति वा? एकं पदमस्ति संस्कृते. कृपणः प्रायः. कृपणः कृपणः कदर्यः दुष्टा इत्यादि. सम्यक् उक्तं महोदय. एतत् एषः गुप्तधनः कदर्यः इति उक्त्वा अतः न वरः इति न इति पदस्य न वरः इति सञ्चयरहितः अपि वरमेषः गुप्तधनः न एषः कदर्यः गुप्तधनः इति वदति. अत्र वाक्यं स्पष्टमस्ति किल? इत्युक्ते न गुप्तधनः कदर्यः इति न गुप्तधनः कदर्यः एव परन्तु न एषः वरः इति अर्थः अस्ति. सञ्चयरहितः अपि वरमेषः उपभुक्तधनः न तु गुप्तधनः इति अर्थः अस्ति अत्र. पुनः एषः वदति सोमिलकः अग्निहोत्रफला वेदाः शीलवित्तफलं श्रुतं रतिपुत्रफला दाराः दत्तभुक्तफलं धनम्. अहो वेदाः वेदानां फलं किम्? अग्निहोत्र कार्याणि सर्वाणि भवन्ति वेदकारणात् तदेव वेदानां फलम्. अतः वेदाः अग्निहोत्रफलाः खलु. शीलवित्तफलं श्रुतं. श्रुतम् इत्युक्ते ज्ञानं पठनं शास्त्रपठनम् इत्यादि सर्वं श्रुतं. तत् श्रुतिः एतत् सर्वमपि इत्युक्ते वेदाध्ययनं
सर्वमेतत् अस्माकं अध्ययनं सर्वं किमपि रूपं तत् किं फलं तेन इत्युक्ते शीलम् उत्तमं भवति, वित्तमपि धनमपि उत्तमं उत्तमं अर्जनमपि भवति, यत्र उत्तमगुणाः भवन्ति तत्र सुखं भवति किल तादृशं फलं श्रुतं श्रुते इत्युक्ते ज्ञानेन श्रुतेन श्रुतिपठनात् शीलवृत्तफलं श्रुतम् इति वदति। पुनः दाराः इत्युक्ते पति वा पत्नी वा तत्सर्वं तत् रति काम पुत्र फलं यत्र भवति तत् दाराणाम् इति वदति। पुनः धनस्य किं फलम् इति चेत् दत्तभुक्तफलं धनम् इत्युक्ते धनस्य कार्यमस्ति दानमेव इति वदति। दानं भोजनं, दानं स्वस्य आनन्द अनुभवं, भुक्तम् इत्युक्ते आनन्द अनुभवं, तत् मुख्यम् इति वदति। इत्युक्ते दानं न कृत्वा स्वार्थं यत्र भवति कृपणः वत् यथा जयतिलाल महोदय उक्तवान् तत् न कर्तव्यम् इत्येव श्लोकस्य सारांशः। अग्निहोत्रफलाः वेदाः शीलवित्तफलं श्रुतं रतिपुत्रफलादाराः दत्तभुक्तफलं धनं तत् विधाता मां दत्तभुक्तधनं करोतु इति वरम् इदानीं याचते सः सोमिलकः। न किमपि मम कार्यं गुप्तधनेन इति वदति। मम किमपि न कार्यं गुप्तधनेन। ततः सोमिलकः दत्तभुक्तधनः सञ्जातः। Here ends the story. सोमिलक story. अतः अहं ब्रवीमि अर्थस्य उपार्जनं कृत्वा इति मन्त्रकः वदति तत् भद्र हिरण्यक एवं ज्ञात्वा धनविषये सन्तापः न कार्यः। अथ विद्यमानमपि धनं भोज्यबन्ध्यतया तद् अविद्यमानं मन्तव्यं, विद्यमानमपि धनम् अविद्यमानं मन्तव्यम् इति वदति। तर्हि वयम् इदानीं किञ्चित् चर्चां कुर्मः वयं सर्वे अपि। पुनः अहं अत्र गच्छामि तत्र यत्र पुरुष इत्युक्ते कर्तृपुरुषः वदति कर्मपुरुषः तयोः सम्भाषणं भवति। पुनः तत्र गच्छामि, स्मारयामि, भवन्तः किञ्चित् वदन्तु कृपया। अत्र तदा असौ परस्परं सुवर्णशत स्थित्वा सुवर्णशतत्रयोपार्जनं प्रथमं करोति एषः सोमिलकः किल। इदानीं भवन्तः सर्वे अन्म्यूट् कुर्वन्तु कृपया। कृत्वा भूयः स्वगृहं प्रस्थितः। अथ अर्धपथे मार्गमध्ये गच्छतः तस्य कदाचित् अटव्यां पर्यटतः भगवान् रविः अस्तम् उपागतः। तदा असौ व्यालभयात् स्थूलतरवटस्कन्धमारुह्य यावत् प्रसुप्तः तावत् निशीथे रात्रौ स्वप्ने द्वौ पुरुषौ रौद्राकारौ परस्परं प्रजल्पन्तौ शृणोति। तत्र एकः भोः कर्तः त्वं किं सम्यक् न वेत्सि यत् अस्य सोमिलकस्य भोजन आच्छादनात् अभ्यधिकं धनं किमपि नास्ति, अभ्यधिका समृद्धिः नास्ति। तत् किं त्वया अस्य सुवर्णशतत्रयं प्रदत्तं? भोः कर्मन् मया अवश्यं दातव्यं, व्यवसायिनां दातव्यं, परिणतिः तु त्वत् आयत्ता इति वदति। अथ यावत् एषः कौलिकः सोमिलकः प्रबुद्धः सुवर्णग्रन्थिम् अवलोकयति तावत् रिक्तं पश्यति, सर्वं धनं गतं, महता कष्टेन उपार्जितं वित्तं हेलया क्वापि गतं। पुनः सुवर्णशतपञ्चकम् अर्जयति किल। किं पुनः वदति तत्र एकः प्राह भोः कर्ता किं त्वया एतस्य सुवर्णशतपञ्चकं प्रदत्तं? तत् किं न वेत्सि? तत् भोजनाच्छादनाभ्यधिकम् अस्य किञ्चित् धनं नास्ति। भोजन आच्छादन अभ्यधिकं
धनं किञ्चित् नास्ति अस्य सुमिलकस्य बहुकर्मन् मया अवश्यं देयं व्यवसायिनां तस्य परिणामः तु त्वत् आयत्तः परिणामः त्वदायत्तः तन् किं माम् उपालम्बसि why are you blaming me उपलम्बयसि इति वदति. So 4 conversations, that and then this one we just saw. So with all this, भवन्तः वदन्तु इदानीं कर्तृ किमर्थम् एवं करोति कर्तृ-अधिष्ठानपुरुषः कर्म-अधिष्ठानपुरुषः एवं विशिष्य अत्र minus and subtraction here. अस्तु एतत् वदन्तु नो चेत् अन्यः अधिकः व्ययः निर्मितः अस्य वाक्यस्य अर्थं वदन्तु मया पुरुषस्य लाभप्राप्तिः दातव्या इत्युक्ते किम् इति वदन्तु. कर्मफलम् आवश्यकम् एव इति. उत्तमम् उत्तमम् उत्तमं. यत्र एतत्र गुप्तधनस्य भोजनं दत्तं किल एतत् किल तत्र कर्तृकारकस्य तु तत्र किं भवति तत्र श्रमस्य परिश्रमस्य तत्र फलं दातव्यम् इति अस्ति. कर्मपुरुषस्य एव तत्र उद्देश्यस्य फलं दातव्यम् इति अस्ति. क्रियायाः फलम् एकस्य अन्यस्य तु तत्र उद्देश्यस्य फलम् इति. किञ्चित् विशदीकरोतु उभौ अपि भवन्तौ. अनन्तमहोदय किञ्चित् वदतु कृपया वदतु. महोदय वदतु भव्य महोदय वदतु. न तत्र उभयत्रपि कर्तृकारक तत्र गुप्तधनः अनन्तरम् अन्यः अपि तत्र भोजनं ददाति एव, किन्तु एकस्य गृहे तु रोगः आपतितः तत्र व्ययस्य तत्र समीकरणार्थम् अन्यस्य गृहे तु बहिर्तः तत्र राजगृहात् धनम् आगतम्. उभयत्रपि व्ययः तु तत्र क्रिया तु समाना जाता, किन्तु उद्देशः तयोः तत्र भावः उद्देशः भिन्नः आसीत् इति कृत्वा भिन्नपरिणामं सञ्जातम् इति. कर्मकारेण भिन्नफलं सञ्जातम्. अति उत्तमं. किन्तु अन्ततो गत्वा अकौण्टिङ्ग् सम्यक् अभवत् इति. समीकरणं यथा उक्तवती व्ययस्य समीकरणं सम्यक् उक्तम्. प्रथमे सन्दर्भे सः चौमिलकः अर्जनं करोति, किन्तु गच्छति हस्ततः गच्छति. कारणं किं? पूर्वजन्मनि कृतं कारणं वा? किमर्थं चेत् सः अर्जनं तु कृतवान्, किं हस्ततः बहिः गच्छति? भवतः प्रश्नः औट् आफ् सिलेबस् अस्ति. इत्युक्ते कथा मध्ये तत् पूर्वम् उक्तम्. इदानीं स्कोप् अस्ति, कथा मध्ये अस्ति स्कोप्. उत्तमं, वेरि गुड् क्वश्चन्. तथैव स्यात् खलु, पूर्वजन्म कृतं यत् पापमस्ति तेन न तिष्ठति एव. परिश्रमस्य फलं तु आयाति एव इति कृत्वा तस्य परिश्रमस्य फलं तु आगतः. Very correctly, both are absolutely right. Very good job. कदाचित् अस्माकं जीवनेपि एतत्. Right. Very good job. Because see, we also lose money what we earn, but it happens over a long period of time. Then we suddenly think, how did it go? So in the story, they make it like kshanena gatam ratro. In a minute, everything is gone. So it's not literal; it is figurative, you know. So right. तर्हि अन्य किं वदन्ति भव्यमहोदयाः उद्देशस्य तत् you said it very well. अन्य किं वदन्ति तत् किञ्चित् विशदीकरन्तु तदेव. इत्युक्ते तत्र किं करोति भोजनं दत्तम् इति तत्र समीकरणं कथम्, अत्र अधिकः व्ययः कृतः इति तत्र कथम् इति किञ्चित् विशदीकुर्वन्तु.
अन्ये अपि। So unmute, let me see. Everybody unmute, please. Okay. So Bhavya Mahoday, Bhavati eva vadatu. I didn't hear anyone. Anyone? Shwamadaya Jantilanti. Any additions? न महोदय पूर्वमेव Okay. सर्वम् उक्तम् उत्तमम् उत्तमम्। So Bhavya Mahoday किञ्चित् विशदीकरोति इदानीं। तत्र इत्युक्ते भोजनं दत्तं कर्मपुरुषेण रोगं कृतं तेन रोगं निर्मितं तथा रोगः निर्मितः पुनः अत्र राजपुरुषस्य अनुग्रहं तत् कृपया किञ्चित् विशदीकरोतु इत्युक्ते उद्देशस्य विषये किञ्चित् विशदीकरोतु भवती कृपया। मां पृच्छति वा महोदय? अन्ये आम् न अस्तु, अन्य क्षम्यतां। प्रायः एकस्य तु तत्र स्वधने तत्र किम् अस्ति, अधिका प्रिया वर्तते इति कृत्वा अन्यान् तत्र सः तु न वितरति एव इति कृत्वा अवमर्यादसहितं सः तु मर्यादेन सः न करोति खलु, आदरः सः न प्रकटयति गतमाततम् आगतम् अतिथिं प्रति। तत्र धनं तु केवलं स्वस्य कृते इति तस्य किमस्ति, ग्रीडिनेस् किं वदामः, लोभः वर्तते। किन्तु अन्यस्य तु किम् अस्ति, तादृश दानशीलः अस्ति सः। सर्वे अपि तत्र स्वस्य धनं तु सर्वेभ्यः आददाति इति कृत्वा तत्र भेदः वर्तते उभयोः। स्वार्थे किमपि करोति चेत् स्वार्थं किमपि करोति चेत् किमपि अन्यं किमपि अस्मात् गच्छति समीकरणार्थं। किन्तु दानं करोति चेत् कुत्रतः आगच्छति तद्धनं, तदेव उभयत्रापि अकौण्ट् इस् बैलेन्स्ड्। तो इदानीम् उद्देशविषये किञ्चित् वदतु इत्युक्ते कार्याणाम् उद्देशः कर्तॄणाम् उद्देशफलस्य तत् किञ्चित् वदतु भव्य महोदय भवति। अत्र किम् इत्युक्ते एवं चिन्तयामि, अस्माकं जीवने अपि एवमेव सम्भवति। कदाचित् वयं व्ययं कुर्मः, सर्वमपि कुर्मः, किन्तु प्रश्नः उदिति किमर्थं वर्धनं न जायते, किमर्थं तस्य फलं न लभते। अस्माकं अहं तु दानं सर्वं कृतवती, किमर्थं कर्मबलं मया तादृश वर्धनं न प्राप्तम् इति चिन्त्यते। किन्तु तदा अस्माभिः प्रायः चिन्तनीयं भवति, तत्र यस्य भावेन वयं धर्मं कुर्मः तद् अस्माभिः परिशीलनीयम् इति। उत्तमं। तर्हि एवं अत्र व्ययः कृतः, तेन राजपुरुषः आगतः, तत्रापि धनं सर्वे अपि अतीव एतत् श्रुतवन्तः इति अवगतवन्तः इति मम भावः एव मुख्यः। भावः एव मुख्यः। वेरि नैस्। तर्हि अग्रे गच्छामः। एवम् उक्त्वा मन्तरकः भद्र हिरण्यक इत्युक्ते मित्र, ये भद्र इति मङ्गल हितं चिन्तयति इति हितकारकः भद्र हिरण्यक। एवं ज्ञात्वा धनविषये सन्तापः न कार्यः इति। यत् अथ विद्यमानमपि धनं भोज्यबन्ध्यतया तद् अविद्यमानं मन्तव्यम्। किमर्थं चेत् गृहमध्ये निखातेन धनेन, इत्युक्ते केचन किं कुर्वन्ति, गुप्तधनसदृशजनाः किं कुर्वन्ति, गृहमध्ये क्वचित् भूमौ
खातनं कुर्वन्ति, खनन्ति, निखातनं कृत्वा गर्तं वा कूपं वा निर्माय तत्र धनं संरक्षन्ति केचन। गोल्ड् काइन्स् इत्यादि पूर्वं तथा कुर्वन्ति किल, तत् सर्वं ते तत्र स्थापयन्ति भूमौ किल। निखातेन धनेन वयं बहिस्तात् किं चिन्तयन्ति, एषः बहु धनिकः इति ते वदन्ति किल। यदि तथा धनिनः चेत्, धनिनः यदि गृहमध्ये निखातेन धनेन धनिनः चेत्, neighbor is also rich, he says. भवामः किं न तनैव तेनैव धनेन धनिनः वयम् इति वदति। इत्युक्ते if it is in the earth, if that guy is rich, then the neighbor is also rich because it's the same thing, he says. So that's why he says, why upabhukta dhana is shreshtaha, gupta dhana is not shreshtaha. Why? It's just amazing how the description is. विद्यमानम् अपि धनम् अविद्यमानम् एव मन्तव्यम् इति वदति। पुनः कथं चेत् गृहमध्ये निखातेन धनेन धनिनः यदि भवति किं न भवामः वयमपि, किं न भवामः वयमपि तेनैव धनेन धनिनः वयमपि इति वदति श्लोकम्। गृहमध्ये निखातेन धनेन धनिनः यदि भवामः किं न तेनैव धनेन धनिनः वयम् इति वदति सुभाषितम्। तथा च उपार्जितानाम् अर्थानां धनानां त्यागः एव हि रक्षणम्। उपार्जितानाम् अर्थानां त्याग एव रक्षणम् इति वदति। तडाग उदर संस्थानां परिवाहः इव अम्बसाम् इति अत्र वदति। अत्र किञ्चित् महोदय, तर्हि सोमिलकस्यापि धनस्य तत्र अपहरणं जायते स्म। किमर्थम् इत्युक्ते सः गुप्तधनः आसीत्, सः तु स्वधनं केवलं तत्र निगृह्य तिष्ठति स्म, वसति स्म। किन्तु यदि सः दानादिकं करोति तर्हि एवं न सञ्जायेत इति अवगन्तुं शक्यते। तत् सत्यं। यत् अनन्त महोदय अपि उक्तवान्, तत् प्लस् in addition to that purvajanma, that limit. And there's another lesson here also, which is, this is another deeper lesson here in this entire story. Since 4 weeks we're studying, is this notion of limit, that what Somilaka is experiencing. Tasmat abhyadikam dhanam nasti iti vati kila, bhojanachanatikam bhojanachanat तस्मात् अप्यधिकं धनं नास्ति इति लिमिट् अस्ति किल। तदेव लोके किं कुर्वन्ति, यतोहि अधिकं न भवति भाग्यं सर्वम् इति ते चिन्तयन्ति। तत्र भाग्यं सर्वम् इति they interpret that as it is all luck, we don't get any more than what we deserve iti they interpret like that, and they don't work at all. So that is the danger. So what this story is telling is we have to work very hard. After working hard, we see a limit is what is the lesson for us. So arhata tu tavateva asti. But After then that doesn't mean we should stop working hard is the reason. So that Dhanartham, donate, and in order to actually enjoy the benefits, or in order to actually keep the benefits that we obtain from working hard, is to actually distribute it to the needy people as well, to make sure that everybody around us is happy. Correct. So many lessons are happening in one story, one shot. Like that is the greatness of Vishnu Sharma. Arjanam karotu, sanchayanam karotu, kintu arhata asti yavat avashikam tadeva. Avashishtam danartham upayogam karotu iti. But remember in Hiranyaka, when he lost the money by fighting with those temple, when he was going to get the food, Hiranyaka, all the money was lost, no? His home was destroyed with the axe, and then they took away all the money, right? Remember that? Then what he says was, you have to fight to get the money back. You have to give your life away to earn money, because money is important. All that lesson he teaches us, no?
So how much you have to work hard to make money, he teaches there. So in general, what people do is, it is all luck, therefore I don't work hard, is where the danger is there. That lesson is also taught, not for us, we all are hardworking, but I'm saying in general how this will help people is what I'm saying. Yeah, that's very beautiful concept. Like, Yeah. we often succumb to that fallacy, Mahodaya. We often. So that's why, thank you for insights in this. There's so many things that is happening in this story. It's not just so that is the greatness of even Vyasa also. When we study Mahabharata also, it's the same way. Ramayanam also is the same way. And Vishnu Sharma also, he does the same way. The story appears as story, but the revelations of each of us is different. So that is another thing that these authors do, which is Valmiki api tateva, Vyasa api, Yesha api tateva. अस्तु वयम् अग्रे गच्छामः. उपार्जितानाम् अर्थानां त्यागः एव. इदानीं इदानीं किं भवति अत्र, उपार्जितानाम्, इदानीम् अनन्तमहोदय अपि उक्तवान् किल, त्यागः एव, भव्यमहोदय अपि, त्यागः एव तत्र रक्षणम् इति वदति. एतत् न दृश्यते, स्पष्टं न भवति, अतः उदाहरणं वदति एषः विष्णुशर्मा. इदानीं एतत् उपमानं वदति अत्र. उपार्जितानाम् अर्थानां त्यागध्यानमेव रक्षणं. So some don't understand how can that become rakshanam when you give away money. It's what they don't understand. So he explains it. Tadagodara samsthanam parivaha iva ambasam. So ambasam itukte jal. Idanim tadagaha bhavati. Tadagaha yadi tadaga udara samsthanam parivaha अत्र दर्शयामि. इदानीं क्षेत्रं भवति, फील्ड्स् भवन्ति किल, फील्ड्स् मध्ये लेक्, फ्रम् दट् लेक् if the paths are made, parivaha, paths are made to the fields to feed water to the fields, then dhanyam, sasyam, vrikshasya phalani, all of them will be productive, fruitful, right? If we don't share that water and keep that in that lake only, if that flow is not happening, then that lake will get muddy and destroyed. Like with all the fish and everything. If the flow is not continuous, there is no purity, is what he says. प्रभूतं जलम अस्ति किंतु धान्यम नास्ति इति. Dhanam nastyati, it gets धान्यम नास्ति. So yeah, you're right, Mode. So what happens is that lake will get destroyed with all that pollution and everything. If the flow is continuous, you're helping the fields and all that. So, but anyway, let us look at the Bhashyam and then get more insight with the words and meanings. So that way. In Supamanam. Sanchadittam dhanam pratipala prada. Vidhata brahma santapah dukkam bhoga upabhoga shunyataya avidyamanam anupastitam punaha atra danam bhogo nashastre parivaha tyagaha vyayaha parivaha ityukte kshetre prapanam. So this is what I was trying to explain that meaning for you. So from the Bhashyam, that's what I was trying to get. This is what I was trying to get to show you. That's all. Just that shloka to make this more clearer. So tadagodara samsthanam udare, if you keep it in the same tadaga udaram, in the stomach of that lake only, that water
eventually will get, when it is unutilized, it becomes so kalushitam bhavati iti. Some lakes, at least, not all, but some lakes, if it is not used, it gets unutilized, it gets useless at some point. So like that, tyaga dhanam tena eva udara swabhavam tena eva दातव्यम भोक्तव्यम धन विषये संचयः न कर्तव्यः पश्य इह मधुकरीणां संचितम् अर्थं हरन्ति अन्ये इति अपि अस्ति अत्रापि पश्यन्तु इदानीं दातव्यं भोक्तव्यम् अनुभवमपि कर्तव्यं धनविषये sanchayah na kartavyah. That's all he says. Means like dig and put it in it's a relative thing. Sometimes we have to do sanchayah to foreseeable expense. We have to do that, but just don't keep it elsewhere is all he's saying, because we have to earn and save it, so we use it for something else. That is different. But this is like unutilized and keep it somewhere else for just like that. That is what this means. Pashya madhukarinam sanchitamartam haranti anye. Here also, madhukaraha kim kurvanti. Madhukari kim karoti. Madhukari sanchayam karoti kila. Madhu sanchayam karoti. Sanchitam madhu artham, all that somebody else is taking away. So if it is kept for a long time, what happens is somebody else, and there is also this book. Go ahead, मनुष्य एव हरति Yeah, मधुकरी. exactly. Yeah, exactly. So we have, there's so many ways that there's also this Kadambari book. Sometimes we'll study Kadambari book also. There is Lakshmi Swarupam. That is also Kavyam. That is also a great book for us to study at some point. Tatrapi Bana Bhattaha Kavihi Nirupayati Lakshmi Swarupam. How Lakshmi will not stay at one place. It will go away how much ever we try to hold it. Tadapi bhavati haranti eva. So I think you're getting Anyacha Danam Bhogaha Nashaha Tisraha Gatayaha Bhavanti Vittasya Dhanasya Kati Gatayaha Bhavanti Kati Margaha Bhavanti Ityukte Trayaha Margaha Bhavanti Tisraha Gatayaha Bhavanti Ekah Margah Danam Ditya Margah Bhogaha Tritiya Margah Nashaha. So only three kinds of ways the money will travel is what is. Yona dadati na bhunkte. If the first two are not done, what happens is what he says. Yona dadati na bhunkte tasya trutiyah gatihi bhavati. Very nice sloka. Danam bhogah nashah tisrah gatayah bhavanti vittasya. Yona dadati na bhunkte tasya trutiya gatihi bhavati. Nasha gati. Evam jnatva vivekina न स्थित्यर्थम वित्तोपार्जनम कर्तव्यम यतो दुःखाय तत् वदतु न किमपि no, so जीवने आदान प्रदानं भवतु right तत्र आदानात् अधिकं प्रदानं तत् अपि शास्त्रं सूचयति right अतः सृष्टि सम्यक् चलति ततः एव पंचम यज्ञाः एव तदर्थमेव उक्ताः भगवद्गीतासु एषा कथा अपि तादृशं बोधं करोति आम् महोदय किञ्चित् विशदीकरोतु महोदय यथा सो यथा तत्र समुद्र अस्ति राइट समुद्रः जलं ददाति सो यदि समुद्रः जलं न ददाति तर्हि मेघः न सम्भवति सो यदि मेघः न सम्भवति तर्हि वृष्टिः न भवति अन्नं न भवति तर्हि
किमपि न प्रवर्तते। सो यदि वयं किमपि ऐ मीन् किमपि अर्जयामः, तत् वयं न ददामः, तर्हि सृष्टिचक्रं सम्यक् न चलति। अतः सृष्टि ऐ मीन् अदृष्टशक्तिः एव, यदि वयं न दद्मः तर्हि अदृष्टशक्तिः एव अस्मात् नयति, अन्यं ददाति। यथा मधुकरी मधु संग्रहति किन्तु अन्य हरति। सो यदि न दद्मः तर्हि बलात् अपगच्छति। अपगच्छति, उत्तमम्। किन्तु अपह्रियते। इदानीन्तनकाले भोगः एव प्राधान्यम् इति। No, अद्यापि एतस्य प्रतिस्पन्दनं भवति किल। इदानीन्तनकाले वयम् इन्वेस्ट्मेण्ट् सर्वं कुर्मः, तस्य तु गतिद्वयं भवति। एकः अत्रैव आसीत् किल, गृहमध्ये स्थापयति चेत् अन्येषां फलं भवति इति। सो यदा वयं कुर्मः, CEO सर्वं धनं हरति, अनन्तरं तु स्टाक् मार्केट् यदा पतति धनं सर्वं गच्छति एव। सो सर्वेषु कालेषु शास्त्रस्य प्राधान्यमस्ति इति। अत्युत्तमम्. That's very good. Yeah, Shastram, the definition of Shastram itself is like that. Sarveshu sthaleshu, sarveshu desheshu, sarveshu pradesheshu uchitam bhavati. देशकालातीतः। Deshakala. Sarva contexts also. Sandarbeshu, sarveshu sandarbeshu bhavati Shastram. Sarveshu pradesheshu, sarveshu kaleshu. That is the definition of Shastram. It is applicable like Anantamodaya and Pushpamodaya was saying. So that's why, our study of Niti Shastram, whatever it is, in Mahabharatam also there is Yoga Shastra and Bhagavad Gita is there. So Mahabharatam is completely with Shastram only. अनन्तरं तत् शस्त्रमपि अस्ति। शस्त्रवत् उपयुज्य वयं कार्यं कुर्मः। Right. Very nice, very nice. Yeah. So what all the Shastram we have, like Mahabharatam is endowed with like Vidura Niti Shastram there is, and then so many Shastras are there. Mahabharatam study is just incredible actually. And then especially this Nala Damayanti story is also just amazing. When in Dharmaraja discussion, and there Draupadi will elaborate how that luck and hard work and randomness, how they play a role in one's accomplishments. That's amazing. Anyway. So Danam Bhogo Nashaha Tristaha Gateha Bhavanti Vittasya Yona Dadati Na Bhunkte Tasya Trutiha Gatir Bhavati Evam Yata Vivekina Nastityartham Vittoparjanam Kartavyam Yato Dukkhaya Tatu Uktam Cha Danadikeshu Vidyante Ye Atra Murkaha Sukhashayaha Tapta Grishmena Sevante Shaityartham Te Hutashanam इत्यपि अत्र अस्ति। सुखाभिलाषे ये तिष्ठन्ति तेषां किं भवति चेत् यथा आतपः भवति, सूर्य आतपः भवति किल, सूर्यतापः भवति किल, अग्रिमे सप्ताहान्ते वयं पठामः एतत्। इदानीम् एतत् दानं भोगो नाशः तिस्रः गतयः भवन्ति वित्तस्य यो न ददाति न भुङ्क्ते तस्य तृतीयः गतिर्भवति। एतावत् पर्यन्तम् उक्त्वा वयम् अग्रे पश्यामः। इदानीं कश्चित् काचित् मङ्गलश्लोकं वदन्ति, सर्वे भवन्तु सुखिनः, कृपया। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरि ओम। सर्वं श्रीकृष्णार्पणमस्तु। गुरुभ्यो नमः। धन्यवादः। धन्यवादः। बहुत उत्तमम्।